तर्हि वक्रतुण्ड महाकाय इति प्रथमः श्लोकः। शिवत्स भवानेव वदति वा? वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। रम्य तत्र पठामि संस्कृतं नित्यम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं नित्यं सम्यक् ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। सम्यक्। सरयु इष्टदेवता प्रार्थना। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते। सम्यक् उत्तमम्। अस्तु तर्हि वयम् अग्रे सरामः। तत्र अहं किं वदामि स्म, एषः शिवत्सः उक्तवान् तत्र महती वृष्टिः अस्माकं प्रदेशे इत्युक्ते तत्र बेङ्गळूरुनगरे। परन्तु अत्र विपर्यासः इत्युक्ते किं वदामः, अग्निः अत्र अस्ति। यः सायङ्काले आरब्धः, लेट् आफ्टर्नून्, तत्र अहं दर्शयामि तत्र कुत्र भवति इति। अत्र कुत्र अस्ति, एकक्षणम्। अत्र अस्ति, अत्र अस्ति। अत्र एतत् कोरल् फैल् इति वदन्ति। इत्युक्ते तत्र स्थानस्य नाम कोरल् इति, कोरल् हालो रोड् इति अस्ति। तत्र आरब्धम् अस्माकं गृहतः वितिन् जस्ट् 2 miles तत्र अस्ति। पश्यतु अत्र द्रष्टुं शक्यते वा? कोरल् फैल् एतत्तु यत्र वयं स्मः किल, ट्रेसी इति नगरम् अस्माकं। सो इदानीं दृश्यते वा? ट्रेसी इति नगरम् एतद्। अस्माकं गृहम् अत्र भवति, जस्ट् क्लोस् हियर्, अत्र भवति अप्राक्सिमेट्लि। अस्तु वा? अनन्तरं एतद् फैर् अत्र अस्ति। अत्र 580 इति मार्गः, एषः मार्गः अत्र। सो अत्र fire is all over here. Just 2 miles from where we are actually. ಕಾಡ್ಗಿಚ್ಚು. ಕಾಡ್ಗಿಚ್ಚು. ಸುಮಾರು 12,000 acres. So basically ಇದೊಂದು ಇಲ್ಲಿ ಕಾಣಿಸಲ್ಲ ಹೆಸರಾಗೆ ತಾಳ ಹೇಳ್ತೀನಿ. ಫಾರೆಸ್ಟ್ ಫೈರ್ ಸರಿಯೋ? I know. You know why it happens? Heat. ತುಂಬಾ ಹೀಟ್. ಸೊ ಇಲ್ಲೊಂದು ಚಿಕ್ಕದಾಗಿ ರಸ್ತೆ ಕಾಣಿಸುತ್ತಾ ಇಲ್ಲಿ. ಈ ರಸ್ತೆ ಮೇಲೆ ಇದು ಮೌಂಟೇನ್ ಇದೆಲ್ಲ ಕೂಡ. ಆಲ್ ದಿಸ್ ಥಿಂಗ್ಸ್ ಆರ್ ಮೌಂಟೇನ್ಸ್. ಸೊ ಇಲ್ಲಿ ಪೂರ್ತಿ ಉಂಟು ಇಲ್ಲಿ. ಸೊ ಈ ಕಡೆಗೆ
ಈ ಮೌಂಟನ್ಸ್ ಎಲ್ಲ ಅದು ಈ ಕಡೆ ಪೂರ್ತಿ ಇಟ್ಸ್ ಆಲ್ ಬರ್ನಿಂಗ್ ಹಿಯರ್ ಇನ್ ಆಲ್ ದಿಸ್ ಏರಿಯಾ ಪೂರ್ತಿ. ಲಾಟ್ ಆಫ್ ಸ್ಮೋಕ್ ಅಲ್ವಾ? ಓಹ್ ಲಾಟ್ ಆಫ್ ಸ್ಮೋಕ್. ಆಕ್ಚುಲಿ ಇವತ್ತು ನಿನ್ನೆ ರಾತ್ರಿ ಗಾಳಿ ಹೀಗೆ ಬೀಸ್ತಾ ಇತ್ತು, ಅಂದ್ರೆ ಆಪೋಸಿಟ್ ಆಗಿ ಬೆಂಕಿ ತರದು. ಅದಕ್ಕೆ ಅದೆಲ್ಲ ಕೂಡ ಆ ಕಡೆ ಬೇರೆ ಕಡೆ ಇನ್ನು ಸೌತ್ ಹೋಗ್ತಾ ಇತ್ತು ಜಾಸ್ತಿ. ಇನ್ನು ಓವರ್ ನೈಟ್ ಏನೋ ಚೇಂಜ್ ಆಗಿರ್ಬೇಕು, ಅದಕ್ಕೆ ಇವಾಗ ಇಲ್ಲೆಲ್ಲ ಕೂಡ ಹರಡ್ಕೊಂಡಿದೆ ಏನು ಇದು. ಹಾ ಹೀಗಾಗಿ ಸೊ ಇಲ್ಲೆಲ್ಲ ಕೂಡ ತುಂಬಾ ಹೇಳ್ದಂಗೆ ಪೊಲ್ಯೂಟೆಡ್ ಹಾ ಇದ್ರದ್ದು ಏನು ಕಾರ್ಬನ್ ಡೈಆಕ್ಸೈಡ್. ಕಾರ್ಬನ್ ಅದ್ರದ್ದು ಬರ್ತಲ್ಲ ಸುಟ್ಟಾಗ ವಾಸನೆ, ಆ ವಾಸನೆ ಉಂಟು ಎಲ್ಲ ಕೂಡ ಹಾಗೆ. ಸೊ ನಿಮ್ಮೂರಲ್ಲಿ 3 ಮಳೆ ಇಲ್ಲಿ ಬರ್ಬೇಕಾಗಿತ್ತು. ಚೆನ್ನಾಗಿದೆ. 40 degrees ಆಗಿತ್ತು, ಟೂ ಮಚ್. ಬೆಂಗಳೂರು ಈ ಸಲ 40 ಡಿಗ್ರಿ ಟಚ್ ಆಯ್ತು. ಓಹ್ 0.6. ರೆಕಾರ್ಡೆಡ್ ಮ್ಯಾಕ್ಸಿಮಮ್. ಆಗ್ತಾ ಇರಲಿಲ್ಲ, 35ಗೆ ಜಾಸ್ತಿ ಆಗ್ತಿತ್ತು ಮುಂಚೆ. ಮಳೆ ಬಂದ್ಬಿಡ್ತಾ ಇತ್ತು ಬೇಗ, ಈ ಸಲ 40 ರೀಚ್ ಆದ್ರು. ಮಳೆ ಲೇಟ್ ಆಯ್ತು. अस्तु, वयम् अग्रे सरामः. सो तर्हि सर्वं कुशलं? तत्र कोऽपि हासन गतवान्? तत्र सुमा तस्याः ಬರ್ತ್ಡೇ ಅಲ್ಲ, celebration, नामकरण कार्यक्रमः. सम्यक् अभवत् वा नामकरण कार्यक्रमः अद्य? किं नाम उक्तवन्तः वा? ಸುಮಾ ಕೇಳಿದೆ, ಸಸ್ಪೆನ್ಸ್ ಬನ್ನಿ ಅಂದ್ಲು. ಅಲ್ಲ ಇವತ್ತು ಆಗಿರ್ಬೇಕಲ್ಲ, ಹೇಳಿರ್ಬೇಕಾ ಅಂತ. अस्तु, सम्यक्, उत्तमं. तर्हि अन्यत् किं सर्वं सुष्ठु वर्तते. सो इदानीं शाला आरम्भः अभवत् शालायाः? अस्तु अस्तु, सम्यक्. सो कदा गन्तव्यं प्रभाते? 8 गच्छामि. तत्र 3:30 आगच्छामि. सो समयः इति भवति, समयः 8 कदा गच्छति? 8 गच्छामि इति वक्तव्यम्. सो समयः 8 भवती कदा गच्छति? तदा भवती वदति 8 गच्छामि. तथैव कदा प्रत्यागच्छति? 3:30 आगच्छामि. 3:30 समाप्तिः भवति वा? परन्तु समाप्तिः कदा? समाप्तिः 3:30 भवति. सो अवगतं किल? ಉದಾಹರಣೆಗೆ ಕನ್ನಡದಲ್ಲಿ ಏನು ಹೇಳ್ತೀವಿ? ಸಮಯ ಎಷ್ಟು? ಸಮಯ 2 ಗಂಟೆ, ಸಮಯ 3 ಗಂಟೆ ಅಂತ ಹೇಳ್ತೀವಿ. ಯಾವಾಗ ಊಟ ಮಾಡ್ತೀಯಾ? 3 ಗಂಟೆಗೆ ಊಟ ಮಾಡ್ತೀನಿ ಅಲ್ವಾ? ನಾವು ಏನೋ ಹೇಳ್ತೀವಲ್ಲ, 3 ಗಂಟೆಗೆ, 3 ಗಂಟೆನಲ್ಲಿ ಅಥವಾ ಏನೋ ಹೇಳ್ತೀವಲ್ವಾ? ಹಾಗೆ ಸಮಯ 3:30. तदा किं करोति? 3:00 किं भवति? 3:00 शाला समाप्तिः भवति. 3:30 गृहम् आगच्छामि, तथा. अस्तु? आम्, सम्यक्, उत्तमं. सुशीला अक्का, भवती वदतु, किं प्रवर्तते? अद्य किं किं कृतवती भवती?
प्रातःसमये पूजासमये प्रभाते पूजां कृतवती अस्तु अनन्तरं संस्कृतश्लोक च रामायणं च पठामि सो संस्कृतश्लोकान् पठितवती रामायणं पठितवती वा सुन्दरकाण्डं सुन्दरकाण्डे कान् श्लोकान् पठितवती सुन्दरकाण्डे वानरसमूहः हनुमन्तः सीतान्वेषणे गच्छतु इति प्रार्थना करोमि करोति अन्ये वानराः हनुमन्तं सीतान्वेषणार्थं गच्छतु इति प्रार्थनां कुर्वन्ति तान् श्लोकान् भवती पठितवती स्मरति वा कमपि श्लोकम् न पठामि सम्यक् भवती पठितवती परन्तु स्मरति वा एकं श्लोकं स्मरतु स्मरतु भवती एकं श्लोकम् अस्तु रम्ये भवती किं कृतवती अद्य अहं प्रतिदिने यथा पाकं करोमि तथैव पाकं कृतवती किं पक्ववती अद्य उप्पिट् कृतवती अनन्तरं उप्पिट्टु इत्युक्ते कीदृशम् उप्पिट्टु सामान्यम् आसीत् अथवा किमपि योजितवती बात् टैप् क्याबेज् टೊಮೆಟೊ उपयोगं उपयुज्य उप्पिट् कृतवती अनन्तरं केवलम् उप्पिट्टु एव आसीत् किमपि मधुरमपि आसीत् मधुरमपि फङ्क्षन् मधुरं ह्यः अहं श्रीनिवासकल्याणं द्रष्टुं गतवती तस्य लड्डु आसीत् ओह ततः प्राप्तं लड्डुकं भवती परिवेशितवती अस्तु अनन्तरं हुळि भवति क्वथितं क्वथितं वा हुळि वा हुळि प्रातः काले भोजनार्थं कृतवती अस्तु अनन्तरं तस्य शाला अस्ति किल श्वः तथा सर्वं योजयितुं योजयामि तस्य शालायाः सज्जीकरणं कृतवती किम् इच्छति शालां नीतव्यं नयति नेतव्यं करेक्ट् अस्ति सम्यक् उत्तमं सो भवान् किं कृतवान् श्रीवत्स कार्यमस्ति महती कार्यम् आफीस् इदानीमपि अन्येषु स्क्रीन् मध्ये कार्यमेव भवति अस्तु सङ्गणके कार्यं कृतवती प्रातः आरब्धं सप्तदिनः कम्पनी चतुर्विंशति सप्तदिनः कार्यमेव कृतवान् एवं 24/7 कार्यं वा ब्रेक् एव नास्ति किमर्थं तत्र किमपि प्रवर्तते वा इदानीं यूरोप् मध्ये रिसेशन् अस्ति किल तद् हेड् कौण्ट्स्
रिड्यूस् भवति तदापि इण्डिया मध्ये कार्यम् अधिकम् अभवत् ओ सो ततः अत्र प्रेषितवन्तः सन्ति ओहो सो तत्र बहु पीडा अस्ति वा यूरोप् मध्ये कार्यविषये आम् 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 अस्तु तर्हि कुत्रापि न गतवान् गृहे एव स्थित्वा केवलं कार्यं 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 तदर्थमेव भवतः पुत्री चिन्तयति कार्यं विना भवान् अन्यत् किमपि न कृतवान् अद्य इति कार्यमेव जीवनस्य कार्यमेव जीवनस्य लक्ष्यं वा 50% office. 90% ಆಫೀಸು 10% ಅವಳಿಗೆ ಗೊತ್ತಾದಾಗಿಂದ ಕರೋನಾ ಕಾಲೆ एतद् पञ्चवर्षीय पुरा किम् अभवत् इति न न जानाति पञ्चवर्षीय करोनाकालानन्तरम् अहं गृहे एव कार्यं करोमि किल तद् द्रष्टुं तथा आरम्भे तस्याः एतत् भवति स्म मम पिता कार्यं करोति वा कार्यार्थं गच्छति वा न वा इति आरम्भे प्रायः आसीत् अनन्तरं यदा यदा कदापि सा आगत्य भवन्तं पृच्छति अस्तु क्रीडतु तत् करोतु एतत् करोतु इत्यादिकम् अथवा रम्या भवन्तं पृच्छति अथवा भवतः माता भवन्तं पृच्छति यः कोऽपि पृच्छति भवान् तु वदति कार्यमस्ति इति अथवा अस्तु सर्वे आगच्छन्तु भोजनं कुर्मः भवन्तः खादन्तु अहम् अनन्तरं खादामि इति भवान् वदति तत् श्रुत्वा एषः चिन्तितवती ओ इत्युक्ते प्रायः एतस्य कार्यमस्ति परन्तु कार्यमेव अस्ति एतस्य इति सत्यम् अवगतवती अवगच्छति इदानीं प्रवृद्धा जाता बेळुदलु ಅಂತ ಹೇಳಕ್ಕೆ ಪ್ರವೃದ್ಧ वर्धते इति क्रियापदं प्रवृद्धा जाता सर्यो भवती वदतु भवत्याः कार्यदिनं कथमासीत् गत सप्ताहे गतवती गतसप्ताहे मम जन्मदिनम् आसीत् ओ वाव् जन्मदिनस्य शुभाशयाः इदानीं भवत्याः वयः किम् वयः आयु 10 वर्षीया वा वाव् सो डबल डिजिट अभवत् सो उत्तमं सो इत्युक्ते भवती अपि मार्च् बार्न् वा मे मासः क्षम्यतां मे मासः किम् अभवत् अस्माकं गृहे किम् अभवत् पार्टी अभवत् भवत्याः सख्यः आगतवत्यः वा मित्राणि कति जनाः आगतवन्तः 20 उपरि फ्रेंड्स् एव 20+ पेरेंट्स् मित्राणि अपि मातापितरः मातापितरौ सम्यक् सो तत्र किं कृतवती भवती दिने किम् अभवत् केक् कट् तदनन्तरं ज्यूस् केक् नाम किम् केक् एव आसीत् वा अथवा किम् चाक्लेट् ट्रफल् केक् ओ अस्तु
यूनिकॉर्न् something. अनन्तरं अनन्तरं तस्य पितुः अधिकं कार्यं करोति किं कार्यम् इत्युक्ते सर्वम् आनयितुं सर्वं योजयितुं कार्यं तद्दिने किञ्चित् डिफ्रेण्ट् भवति विरामः आहाहा। विरामः स्वीकृतवान् कार्यालये ओ कार्यालयात् अस्तु सर्वं कार्यस्य विरामः। योजनम् अस्ति किल कार्यं आहाहा। जन्मदिनस्य सेलिब्रेशन् चिप्स् आनयतु बाकरवाडी आनयतु समोसा आनयतु केक् आनयतु आनयितुं खाद्यवस्तूनि खाद्यानि खाद्यानि अस्तु सम्यक् उत्तमं सो तर्हि सर्वे तत्र भवत्यः मित्राणि आगतानि अनन्तरं सर्वे उक्तवन्तः जन्मदिन शुभाशयाः इति उत्तमम् अस्तु तर्हि वयम् अग्रे सरामः एकां कथां पठामः बहु कालतः कथां न पठितवन्तः शीघ्रं पठित्वा तत्र का कथा किं गिफ्ट्स् अपि मिलति ओ किं किं प्राप्तवती पिरामिड् आफ् गिफ्ट्स् पिरामिड् आफ् गिफ्ट्स् वा स्कूल् अड्वाण्टेजस् लंच ಬಾಕ್ಸ್ ಪೆನ್ಸಿಲ್ಸ್ ವಾಟರ್ ಬಾಟಲ್ ಆಮೇಲೆ ಸ್ಪೆಷಲ್ ಇನ್ನೊಂದು ಕ್ರೀಡಾ ಇದು ಅದು ಹೇಳ್ತೀನಿ ಇರು. ಏಕಂ ಸೈನ್ಸ್ ಕಿಟ್ मिलति एक्सपेरिमेंट तत्र एतदपि आसीत् अहं विस्मृतवान् तत्र संस्कृत प्रमोशन् फौण्डेशन् जनाः ते एकं संस्कृत क्रीडनकं ते निर्मितवन्तः सन्ति बहु सम्यक् अस्ति तद् maybe it's still available previously it was किं वदामः किमपि डिस्कौण्ट् रूपेण भवति स्म परन्तु तद् मार्च् मासपर्यन्तमेव आसीत् सो तर्हि तद् भवानपि क्रीणातु इट्स् अबौट् 500 रुपीस् वा किमपि भवति अनन्तरं गृहे सा अनन्तरं अन्ये जनाः आगच्छन्ति चेत् क्रीडितुं शक्नोति संस्कृतक्रीडा तत्र अहं अन्विष्य प्रेषयामि तत्र लिङ्क् इत्यादिकं भवान् क्रीणातु अस्तु सम्यक् तर्हि का कथा भवतु मे मासस्य जून् ओ जून् मासः इतोपि न भवति किमर्थम् इत्युक्ते अत्र विलम्बेन आगच्छति किल चिन्ता नास्ति एकक्षणम् ಯಾವುದು ಪೂರ್ವೋತ್ತ ವಾಕ್ಯಾನಿ पूर्वोक्त संबंध तदात्म्य वाक्यानि स्वीकुर्मः किन्तु बहवः जिज्ञासवः तत्र संसहमितं सामतिं न दृश्यन्ति साम्यं केवलवाक्यं ಓದ್ಬೇಕನ್ನ ಅವಾಗ ಗೊತ್ತಾಗತ್ತೆ ಸ್ಪೆಲ್ಲಿಂಗ್ ಮಿಸ್ಟೇಕ್ ಆಗ್ತದೆ ಸುಮ್ಮನೆ ಓದ್ತಾ ಇರ್ಸೋದು ಅದಾದ್ರೆ ಕ್ವಶ್ಚನ್ ಬರುತ್ತೆ ಯಾವ್ದು ತೋರಿಸು ಯಾವ್ದು का कथा
मे मासे मे मासे मे मासे वा अस्तु तत्र एकक्षणम् अहम् अत्र सैन् अप् करोमि कारणम् पिच्छधारिता कारणम् एकक्षणं तत्र पुष्टसङ्ख्या किं वदतु सैन् करोमि अत्र नंबर मे मासे इत्युक्ते तत्र भारतस्य ध्वजः अस्ति किल तत् किल भारतस्य ध्वजः भारतस्य ध्वजः आम् अस्तु एलेक्षन्स् निर्वाचन निर्वाचनस्य सत्यं सो भवती किम् उक्तवती पृष्ठसङ्ख्या कथायाः 39 नाम किम् पिच्छधारिता कारणम् पिच्छधारिता कारणम् संख्या पुटसंख्या का संख्या 39 अस्तु 39 वा 39 अस्तु क्षम्यताम् अहं तु प्रथमं तु 23 इति कृतवान् अनन्तरं 19 इति कृतवान् इदानीं तु वयं पठितवन्तः किल न पठितवन्तः किल अस्तु पठामः अस्तु तत्र मम समीपे अपि अस्ति अत्र अहं प्राप्तवान् एकक्षणं किं करणीयम् एतत् अन्वेषणं तद् नास्ति एतत् किमस्ति ज़ूम् इन् अत्र प्राप्तवान् किञ्चित् एतत् करोमि अस्तु सम्यक् अधुना अत्र कुर्मः एकक्षणम् अत्र द्रष्टुं शक्नुवन्ति वा तर्हि पठतु तत्र अम्बा संस्कृत तत्र पुस्तकात् पठतु अम्बा रम्या किमर्थं रम्या तु दूरे भवति किल किञ्चित् भवान् अनन्तरं पुत्री च कंप्यूटर् तः पठितुं शक्नुतः श्रीरामः सीतालक्ष्मणाभ्यां सह वनवासकाले अरण्ये यदा सञ्चरन् आसीत् तदा घटिता घटना एषा सो इत्युक्ते अर्थः कः श्रीरामः सीता लक्ष्मणाभ्यां सह सीता अपि तेन सह अस्ति लक्ष्मणः अपि तेन सह अस्ति तो ताभ्यां सह श्रीरामः वनवासकाले वनवासं यदा कृतवान् तदा अरण्ये आसीत् तदा यदा सञ्चरन् आसीत् सञ्चरन् नाम अरण्ये सः सञ्चरति किल एकस्मात् स्थानात् अन्यं स्थानं गच्छति तदा घटिता घटना एषा तदा अभवत् एषा घटना इति अस्तु वा भवान् पठतु निरन्तरम् अटनात्रयः अपि श्रान्ताः आसन् सीता महत्या पिपासया बाध्यमाना आसीत् किन्तु पिपासया बाध्यमाना आसीत् तत्र एवं कुर्मः वाक्यद्वयं पठित्वा
अर्थः कः इति ज्ञात्वा अनन्तरं पठामः। सो निरन्तरम् अटनात् बहु अटनं कृतवन्तः किल, तदा त्रयः अपि श्रान्ताः आसन्, श्रान्तः अभवन्। सीता महत्या पिपासया बाध्यमाना। इदानीं तत्र यथा इदानीं भवान् उक्तवान् बेङ्गळूरुनगरे महती वृष्टिः इति, महत्या वृष्ट्या बाध्यमानं बेङ्गळूरुनगरम् इति, तथा पीडा भवति। सीता तस्याः महती पिपासा आसीत्, सा तस्याः बाधा आसीत्, पिपासा तां बाधते स्म, पिपासा बाधते स्म। अस्तु अक्का, किन्तु समीपे क्वापि जलमूलं न दृष्टम्। अतः रामः प्रार्थितवान्, हे भगवान्, समीपे क्वापि सरोवरादिकं यदि स्यात् तर्हि तस्य प्राप्त्यार्थं मार्गदर्शय इति। मार्गं दर्शय इति। दर्शय इति। सो रामः प्रार्थनां करोति, तत्र किन्तु समीपे क्वापि, क्वापि इत्युक्ते क्वा इति तत्र कुत्र इति अर्थः, कुत्रापि जलमूलं न दृष्टम्, एल्लू कुत्रापि जलं न आसीत्। अतः रामः प्रार्थितवान्, हे भगवान्, समीपे कुत्रापि सरोवरादिकं यदि स्यात् तर्हि तस्य प्राप्त्यर्थं मार्गं दर्शय, कुत्र कथं गन्तव्यं, कृपया मार्गं दर्शयतु इति रामः पृच्छति। रम्य, अल्पे एव काले कश्चन मयूरः आगतः। सः अवदत्, आर्य, अनतिदूरे कश्चन जलाशयः अस्ति, तं प्रति गमनाय अहं मार्गं दर्शयामि इति। दर्शयिष्यामि इति। दर्शयामि इति वर्तमानकालः, दर्शयिष्यामि इति भविष्यत्काले। अस्तु, अल्पे एव काले इत्युक्ते रामः प्रार्थनां करोति, अल्पे एव काले कश्चन मयूरः आगच्छति। सः वदति, हे आर्य, अनतिदूरे इत्युक्ते समीपे एव कश्चन जलाशयः अस्ति, तं प्रति गमनाय, तत्र कथं गन्तव्यम्, अहं मार्गं दर्शयामि इति वदति। रामः किं करोति? रामः एतत् अङ्गीकृतवान्। रामादयः मार्गं यथा जानीयुः तथा स्वस्य पिच्छं तत्र तत्र पातयन् मयूरः डयमानः अग्रे आगच्छत्। गतवान् इति अर्थः। स तत्र अगच्छत् इति, गच्छति इति वर्तमानकाले, गमिष्यति इति भविष्यत्काले, अगच्छत् इति भूतकाले भवति क्रियापदम्। अस्तु वा? सो गतवान् इति यदस्ति तदेव अगच्छत् इति वदामः। गतवान् इति क्रियापदस्य अर्थं ददाति, परन्तु क्रियापदं नास्ति भूतकाले, परन्तु अगच्छत् इति क्रियापदम्। तत्र सुशीलका, पिच्छमार्गं अनुसरन्तः रामादयः जलाशयं प्राप्तवन्तः। तत्र मयूरः मरणदशां प्राप्य पतितः। तैः दृष्टः पर्याप्तं। तत्र मयूरः मरणदशां प्राप्य पतितः, तैः दृष्टः। सो पिच्छमार्गम् इत्युक्ते किं? तस्य पिच्छं भवति किल। उदाहरणं हनुमान्, तस्यापि पिच्छम् अस्ति। पिच्छं नाम किञ्चित् भिन्नं,
तत्र हम्म, अत्र तु तस्य यद् पक्षं भवति, पक्षस्य अन्तिमभागः भवति यद् तदेव पिच्छम् इति वदामः। तत्र एषः भागः पिच्छम् अन्तिमभागः। सो तत्र एवं पिच्छमार्गमनुसरन्तः रामादयः जलाशयं प्राप्तवन्तः। तत्र मरणदशां प्राप्य पतितः सः तत्र मरणदशां प्राप्तवान् आसीत्। अग्रे किमिति पश्यामः। श्रीवत्स, रामः रामः तम् उपसर्य तत्र उपसर्पति, उपसर्प्य सर्प्य रामः तम् उपसर्प्य अपृच्छत्, अये अग्रे अये मयूरे मयूर अये मयूर, एषा दशा परोपकारिणा भवता किमर्थं प्राप्ता? पृच्छति रामः, एषा दशा इत्युक्ते तत्र दशा इत्युक्ते ನಾವು ಕನ್ನಡದಲ್ಲಿ ಅವಸ್ಥೆ ಅಂತೀವಲ್ಲ ಅದಕ್ಕೆ ಈ ಅವಸ್ಥೆ ನಿಂಗೆ ಹೆಂಗ್ ಬಂತು ಅಂದ್ಬಿಟ್ಟು ಏಷಾ ದಶಾ ಪರೋಪಕಾರೇಣ ಪರೋಪಕಾರಂ ಕೃತವಾನ್ ಭವಾನ್ किमर्थं प्राप्तवान् इति। रम्या तदा मयूरः अवदत्, वसन्तकाले अस्माकम् इच्छा स्वयं पतन्ति, तदवसरे वयं कामपि पीडां न अनुभवामि। अद्य तु मया प्रयत्नेन पिच्छाः पातिताः। पिच्छानि पातितानि पिच्छानि तस्मात् मम एषा दशा। सो तत्र किमस्ति, स्वाभाविकतया पिच्छानि यदा पतन्ति तदा तु तत्र चिन्ता नास्ति, परन्तु अद्य अहं किं कृतवान्, अहमेव पिच्छानि पातयामि स्म। तत्र तेन तेन किम् अभवत्, मम एवं दशा आगता इति। सरयु पठतु। तथापि मम तु दुःखं नास्ति, प्रभो रामस्य साहाय्यं कर्तुं मया अवसरः प्राप्तः इत्यतः अहं नितरां सन्तुष्टः अस्मि। तत्र प्रभोः इति अस्ति, अस्तु वा? प्रभो न प्रभोः विसर्गः। प्रभोः रामस्य साहाय्यं कर्तुं मया अवसरः प्राप्तः इत्युक्ते रामस्य साहाय्यं कर्तुम् अवसरं प्राप्तवान् इत्यनेन अहं नितरां सन्तुष्टः अस्मि इति वदति। अक्क, तदा रामः अवदत्, भवतः प्राणवियोगं निवारयितुं मम सामर्थ्यं नास्ति। स्वस्य प्राणापायम् अपि अविगणय्य भवता उपकारः कृतः। अतः प्रत्युपकाररूपेण अग्रिमे अवतारे अहं भवतः पिच्छं सर्वदा शिरसि धरिष्यामि। सो रामः किं वदति, इदानीं तु मयूरः गच्छति, प्राणवियोगः भवति तस्य, परन्तु प्राणान् यदा प्राणाः गच्छन्ति तदा तु निवारयितुं केनापि न शक्यते। सो तदेव रामः अपि वदति, मम सामर्थ्यं नास्ति, भवतः प्राणाः तु गच्छन्ति, तद् निवारयितुं मम सामर्थ्यं नास्ति।
स्वस्य प्राणापायम् अपि अविगणय्य तत्र मनसि न गणयति एवम् उपकारं कृतवान् तदर्थमेव अहं किं करोमि प्रत्युपकारेण इत्युक्ते प्रति उपकारं कर्तुम् इच्छामि तदर्थम् अग्रिमे अवतारे यदा भगवतः अग्रिम अवतारः भवति तदा अहं भवतः पिच्छं सर्वदा शिरसि ददिष्यामि इति रामः वदति शिवत्स अहं भवतः पिच्छं अहं भवतः पिच्छं सर्वदा शिरसि धरिष्यामि उपकारं कृतवान् जन्तुः कदापि न विस्मर्तव्यः इत्येतां नीतिं लोकं सर्वदा ज्ञापयिष्यामि इति एतस्मात् एव कारणात् कृष्णावतारे कृष्णः स्वशिरसि पिच्छं धृतवान् दृश्यते मयूरपिच्छम् इति तत्र आवश्यकं मयूरपिच्छं धृतवान् इति धृतवान् इति दृश्यते सो कृष्णः धृतवान् कृष्णः दृश्यते अवगतवन्तः कथां सो किमर्थं कृष्णस्य शिरसि सर्वदा मयूरपिच्छं भवति इति इदानीं भवति शालायाम् अथवा अन्यत्र कोऽपि पृच्छति भवतीं तदा भवती एतां कथां वक्तुं शक्नोति एषा कथा अस्ति परन्तु तत्र किञ्चित् प्रश्नः भवति चेत् समाधानं किमर्थं कृष्णः पिच्छं धरति इति रामावतारे मयूरः रामस्य साहाय्यं कृतवान् सरेयु बाल्यावस्थे पिच्छं धृत्वा मयूरस्य पिच्छं धृत्वा एवं प्रतिदिनं कृष्ण अलङ्कारं कृतवती स्व अस्तु सम्यक् सम्यक् तर्हि एकं श्लोकं वयं पठित्वा विरमामः समयः अपि जायमानः अस्ति श्लोकः कः इत्युक्ते सरयो भवती एतं श्लोकं जानाति वा प्रथमो हनुमन्नाम इति जानाति वा अस्तु तर्हि लिखामः तं श्लोकं लिखन्तु प्रथमो हनुमन्नाम द्वितीयो भीम एव च तृतीयस्तु भगवत्कार्यसाधकः पूर्णप्रज्ञो तृतीयस्तु पूर्णप्रज्ञस्तु तृतीय भिन्नप्रकारेण भवति लिखन्तु पश्यामः प्रथमो हनुमन्नाम द्वितीयो भीम एव च द्वितीयस्तु ಏನು पूर्णप्रज्ञ तृतीयस्तु भगवत्कार्यसाधकः
लिखितवन्तः वा? प्रथमो हनुमन्नाम द्वितीयो भीम एव च पूर्णप्रज्ञस्तुतीयस्तु भगवत्कार्यसाधकः। आम् लिखितवन्तः? अस्तु तर्हि वयं श्लोकम् एकवारं पश्यामः। भवन्तः किं लिखितवन्तः, अहं किं लिखितवान् इति। अस्तु वा? अस्तु। सो एवं भवति श्लोकः। प्रथमो हनुमन्नाम हनुमन्नाम। सो तत्र हनुमान् नाम अपि भवति तत्र, परन्तु हनुमन्नाम इति तत्र सन्धि। अस्तु वा? द्वितीयो भीम एव च पूर्णप्रज्ञस्तुतीयस्तु एतदपि भवति, अथवा एवमपि सम्यक् एव, एतदपि सम्यक्। पूर्णप्रज्ञस्तुतीयस्तु, क्षम्यतां, तत्र किं लिखितवान्, एतदपि सम्यक् एव, पूर्णप्रज्ञस्तुतीयस्तु तथा, अथवा पूर्णप्रज्ञस्तुतीयस्तु इति, एतदपि सम्यक् एव। अस्तु वा? भगवत्कार्यसाधक इति एकमेव पदम्। अस्तु वा? मध्ये तत्र नास्ति। मौल्याङ्कनं कृतवन्तः वा? Two mistakes. One हनुमन्नामः विसर्गं दत्तवान् तत्र। पूर्णप्रज्ञस्तृतीयस्तु सन्धिः पदच्छेदं कृतवान्, परन्तु पूर्णप्रज्ञः इति चिन्ता विसर्गं विस्मृतवान्। ओ अस्तु, विसर्गः आवश्यकः। आवश्यकं। प्रथमा विभक्ति पूर्णप्रज्ञः, प्रथमा विभक्ति पूर्णप्रज्ञः प्लस तृतीयस्तु विसर्गसन्धि भगवत्कार्यसाधकः। अत्र कोऽपि तत्र रम्या भवति सम्यक् लिखितवती वा? सम्पूर्णं न? अस्तु। सुशीलका? मिस्टेक्। सरयू? जीरो? कापि कृतवती। ಬರೀ ಅಭ್ಯಾಸ ಆಗಬೇಕು. ಪ್ರಥಮ ಹನುಮನ್ನಾಮೋ ಅಂತ ಇರುತ್ತಲ್ಲ, ಹನುಮನ್ನಾಮ न तत्र किम् अस्ति? पुनः वदन्तु। प्रथमो हनुमन्नाम। प्रथमो इति तत्र विसर्ग भवति। प्रथमः हनुमन्नामः तत्र सत्यं तत्र तत्र किं भवति? तत्र हनुमन्नाम अस्ति किल, तत्र द्वितीयो इति अस्ति किल, तदर्थमेव तत्र विसर्गलोपः भवति। हनुमन्नामः इत्येव तत्र, इत्युक्ते यस्य नाम हनुमत् इति अस्ति सः हनुमन्नामः इति भवति। तत्र विसर्ग भवति वा न भवति वा? न, श्लोके न भवति। श्लोकसमये किमर्थं वयं श्लोके सन्धिसहितं वदामः किल, प्रथमो हनुमन्नाम द्वितीयो भीम एव च भगवत् तृतीयस्तु प्रौढप्रज्ञ तृतीयस्तु भगवत्कार्यसाधकः इति तत्र। सो तर्हि तत्र किं भवति? सन्धिच्छेदं कुर्मः। प्रथमः हनुमन्नामः इति तत्र। सो यदि सन्धिच्छेदः भवति तदा हनुमन्नामः इति वदामः। द्वितीयो भीम एव च इति किल, द्वितीयः भीमः
एव च इति च। भवति भीमः इति तत्र पुनः तत्र विसर्गसन्धिः भीमः एव भीम एव इति भवति तत्र अस्तु वा अनन्तरं पूर्णप्रज्ञः तृतीयः तु पूर्णप्रज्ञ तृतीयस्तु भगवत्कार्यसाधकः इति सो भगवतः कार्यं भगवत्कार्यस्य साधकः भगवत्कार्यसाधकः इति ಅದು समासः समासः अस्तु वा अर्थः तु सुलभः प्रथमः भवति हनुमत् नाम तत्र किं भवति हनुमन्नामः इति समस्तपदं तेन किं भवति यस्य नाम हनुमान् सः इति भवति तत्र हनुमान् इति तत्र प्रथमा विभक्ति एकवचने भवति परन्तु शब्दः कः तकारान्तः पुल्लिङ्गः हनुमत् शब्दः हनुमान् हनुमन्तौ हनुमन्तः ನಾವು ಕನ್ನಡದಲ್ಲಿ ಹನುಮಂತ ಇತಿ ಅಂತ ಹೇಳ್ತೇವೆ ಆದರೆ ಸಂಸ್ಕೃತದಲ್ಲಿ ಹನುಮಂತಃ ಇತಿ ಪ್ರಥಮ ವಿಭಕ್ತಿ ಬಹುವಚನೆ ಭವತಿ ಅಸ್ತು ವಾ ಸಹ ಭೇದಃ ಅಸ್ತು सो सः तु प्रथमः द्वितीयः तु भीमः एव अस्ति इत्युक्ते द्वितीयं नाम भीम इति प्रथमः तु हनुमन्नाम द्वितीयः भीमः पूर्णप्रज्ञः तृतीयः एते सर्वे एकस्य एव अवतारः भगवतः वायोः अवताराः तदर्थमेव भगवत्कार्यसाधकः इति अस्तु वा किम् ಏನು मध्वाचार्यस्य द्वितीयः नामः पूर्णप्रज्ञः अनेकानि नामानि आनन्दतीर्थः पूर्णप्रज्ञः एतानि भिन्नानि नामानि अस्तु सम्यक् तत्र मङ्गलश्लोकम् उक्त्वा विरमामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः शुभरात्रिः पुनः अग्रिम सप्ताहे मिलामः श्रीवत्सः किञ्चित् अत्र आगच्छतु फोटो स्वीकुर्मः एकं निद्रा आगच्छति सरयोः 9:00 जातम् अस्तु शीघ्रं फोटो स्वीकुर्मः सम्यक् पुनः स्वीकरोमि अस्तु इदानीं सम्यक् अस्ति अस्तु सम्यक् अस्तु तर्हि वयम् अग्रिमसप्ताहे मिलामः शुभरात्रिः राम राम ಇದೆ ಈಗ ಮಾಡಲ್ಲ ಇನ್ನೊಂದು